सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करल्लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। अष्टमः श्लोकः इदानीं विचार्यते। आदौ श्लोकं पठामः। न जाग्रन्न मे स्वप्नको वा सुषुप्तिः न विश्वो न वा तैजसः प्राज्ञको वा अविद्यात्मकत्वात्त्रयाणान्तुरीयः तदेको वशिष्ठः शिवः केवलोऽहम्। ईश्वरः त्रिविधः इत्येतत् अस्माभिर्दृष्टम्। इदानीम् अग्रे पठ्यते। जीवोऽपि त्रिविधः यथा ईश्वरः त्रिविधः। ब्रह्मादिभेदात् ईश्वरः त्रिविधः इत्येतद्व्याख्यातम्। तथैव जीवः अपि त्रिविधः भवति। जीवः कथं त्रिविधः इत्येतदुच्यते। स्वोपाध्यवान्तरभेदेन विश्वतैजसप्राज्ञभेदात्। स्वस्य उपाधिः, स्वस्य नाम जीवस्य यः उपाधिः, तस्य उपाधेः अवान्तरभेदात् अवान्तरभेदः इत्युक्ते एकस्य एव जीवस्य उपाधौ भेदः वर्तते। स्थूलशरीरः स्थूलशरीरं सूक्ष्मशरीरं कारणशरीरम् इति एकस्मिन्नेव जीवे एकस्य जीवस्य एव उपाधौ भेदः वर्तते। तदाश्रित्य जीवभेदः कथ्यते, न तु स्वतन्त्रोपाधिभेदात्। मम उपाधिः अन्यः, भवतः उपाधिः अन्यः। मम उपाधिः भवदुपाध्यपेक्षया स्वतन्त्रोपाधिः। तदाश्रित्य जीवः त्रिविधः इति नोच्यते। मम उपाधौ एव यः अवान्तरभेदो वर्तते, तदाश्रित्य जीवः त्रिविधो भवति। सोपाध्यवान्तरभेदेन नाम एकस्य एव जीवस्य उपाधौ यः अवान्तरभेदो वर्तते, तेन जीवः त्रिविधो भवति। विश्वतैजसप्राज्ञभेदात् जीवः त्रिविधः। एकः विश्वः, अपरः तैजसः, अपरः प्राज्ञः इति। इदानीं ते के इत्येतदुच्यते। तत्र
अविद्यांतःकरण स्थूल शरीरावच्छिन्नो जाग्रदवस्थाभिमानी विश्वः उपाधित्रय शरीरत्रयावच्छिन्नः विश्वो भवति। तत्र तत्र नाम तेषु त्रिविधेषु जीवेषु अविद्या अविद्या नाम कारणशरीरम्, अंतःकरणम् अंतःकरणं नाम सूक्ष्मशरीरम् इत्यभिप्रायः। सूक्ष्मशरीरं स्थूलशरीरम् इत्येवं शरीरत्रयं शरीरत्रयावच्छिन्नः नाम शरीरत्रयेण सह अभिमानवान्, त्रिषु अपि शरीरेषु अभिमानवान्, जाग्रदवस्थाभिमानी। त्रिषु अपि शरीरेषु अभिमानं कदा दृश्यते इति चेत् जाग्रदवस्थायामेव। अन्यासु अन्ययोः अवस्थयोः त्रिषु अपि शरीरेषु अस्माकम् अभिमानं न दृश्यते। तस्मात् जाग्रदवस्थाभिमानी विश्वः इत्युच्यते। सः एव शरीराभिमानरहितः स्थूलशरीराभिमानरहितः उपाधिद्वयोपहितः स्वप्नाभिमानी तैजसः। सः एव, अत्र सः एव इत्युक्ते यः विश्वः भवति सः एव जीवः तैजसोऽपि भवति इत्यभिप्रायः। वस्तुतः विश्वस्य च तैजसस्य च स्वतन्त्रोपाधिभेदः नास्ति। यदा स्वतन्त्रोपाधिभेदः नास्ति तदा एकः एव जीवः। यदा स्वतन्त्रोपाधिभेदो वर्तते तदा अन्यः जीवः इति वक्तुं शक्यते। यथा मम उपाधिः भवदुपाध्यपेक्षया अन्यः, तस्माद् अन्यः जीवः इति वक्तुं शक्यते। किन्तु अत्र स्वतन्त्रोपाधिभेदो नास्ति, एकस्मिन्नेव उपाधौ अवान्तरभेदो वर्तते इति कृत्वा सः एव इत्युक्तं। सः एव जीवः नाम यः जीवः विश्वः भवति जाग्रदवस्थायां, सः एव स्वप्नावस्थायां स्थूलशरीराभिमानरहितः भवति, उपाधिद्वयोपहितः। नाम तत्र अविद्या अंतःकरणं कारणशरीरं सूक्ष्मशरीरम् इति उपाधिद्वयोपहितो भवति। उपाधित्रयं नास्ति तदानीम्, उपाधिद्वयम् एव वर्तते। उपाधिद्वये तस्य अभिमानं भवति। स्वप्नाभिमानी स्वप्नाभिमानी स्वप्नावस्थावान् तैजसः, सः तैजसः इत्युच्यते। द्वितीयः जीवभेदः। इदानीं तृतीयः प्राज्ञः। शरीर अंतःकरणोपाधिद्वयरहितः, अंतःकरण संस्कारावच्छिन्न अविद्यामात्रोपहितः, सुषुप्त्यभिमानी प्राज्ञः। शरीर अंतःकरण उपाधिद्वयरहितः प्राज्ञस्य शरीरं नाम स्थूलशरीरं नास्ति, अंतःकरणं नाम सूक्ष्मशरीरम् अपि तस्य नास्ति। स्थूलशरीर सूक्ष्मशरीर उपाधिद्वयरहितः।
अंतःकरण संस्कारावच्छिन्न अविद्यामात्रोपहितः सः अविद्यामात्रोपहितो भवति नाम कारणशरीरमात्रोपहितो भवति कारणशरीरमात्रेण सः तस्य अभिमानं भवति किन्तु कारणशरीरे तदानीं सुषुप्त्यवस्थायाम् अंतःकरणस्य संस्कारः तिष्ठति यस्मात् सुषुप्तौ अंतःकरणस्य संस्कारः वर्तते ततः एव यदा सुप्तात् कश्चन उत्थितो भवति प्रबुध्यति तदा अंतःकरणं भूयोऽपि व्याकृतं भवति सुषुप्तौ संस्काररूपेण कारणशरीरे वर्तमानम् अंतःकरणम् उत्थानसमये भूयोऽपि जागर्ति व्याकृतं भवति तस्मात् सुषुप्तौ यद्यपि अंतःकरणं व्याकृतरूपेण नास्ति तथापि संस्काररूपेण अंतःकरणं कारणशरीरे तिष्ठति तस्मात् तस्याम् अवस्थायाम् अंतःकरणं नाम न अंतःकरणम् अविद्या नाम कारणशरीरम् अंतःकरण संस्कारावच्छिन्नम् इत्युच्यते अंतःकरण संस्कारावच्छिन्न अविद्यामात्रोपहितः तादृशः जीवः कदा भवति सुषुप्त्यभिमानी सुषुप्त्यवस्थायां जीवः तादृशो भवति सः एव प्राज्ञः इत्युच्यते एतत्तु वेदान्तेषु प्रसिद्धं सर्वैः ज्ञायते एतेषाञ्च स्वतन्त्रोपाधिभेदाभावेन स्वतन्त्रभेदाभावे अपि अवान्तरोपाधिभेदात् एकत्वे अपि अवान्तरभेदः व्यवह्रियते एतेषां नाम विश्वतैजसप्राज्ञानां स्वतन्त्रोपाधिभेद अभावेन तेषां स्वतन्त्रोपाधिभेदः नास्ति नाम विश्वस्य यः उपाधिः तदपेक्षया तैजसस्य उपाधेः स्वतन्त्रभेदो नास्ति विश्वस्य ये उपाधयः सन्ति त्रीणि शरीराणि तेषां तैजसोपाध्यपेक्षया स्वातन्त्र्यं नास्ति इत्युक्ते मम यत् स्थूलशरीरमस्ति तत् मम सूक्ष्मशरीरापेक्षया स्वतन्त्रं न तिष्ठति यदा मम सूक्ष्मशरीरं वर्तते तदा एव मम स्थूलशरीरं तिष्ठेत् मम सूक्ष्मशरीरम् अन्यत्र गतं मम स्थूलशरीरम् अत्र तिष्ठति इत्येतन्न भवितुमर्हति तस्मात् एतेषां स्वतन्त्रोपाधिभेद अभावेन स्वतन्त्रभेदाभावे अपि तेषां स्वतन्त्रभेदः नास्ति यथा एकस्य जीवस्य नाम मम भवदपेक्षया स्वतन्त्रभेदो वर्तते अहं तु पूर्णतया अन्यः एव जीवः इति वक्तुं शक्यते किन्तु विश्वापेक्षया तैजसः स्वतन्त्ररूपेण अन्यः इति वक्तुं न शक्यते एतदेव विवक्षितमत्र अवान्तरोपाधिभेदात् किन्तु अवान्तरोपाधिभेदः वर्तते
मम स्थूल शरीरापेक्षया मम सूक्ष्म शरीरम अन्यत् एवं अवांतर भेदः वर्तते। मम अवांतरोपाधि भेदः वर्तते। मम उपाधौ एव एकः उपाधिः स्थूल शरीरम्, तदपेक्षया मम सूक्ष्म शरीरस्य भेदः अस्ति। तदपेक्षया एवं भेदव्यवहारः क्रियते, अवांतर भेदो व्यवह्रियते। एवं एकस्य एव जीवस्य अवांतर भेदः अवांतर उपाधि भेद पूर्वकः इत्यभिप्रायः। साक्षी तु सर्वानुसन्धाता सर्वानुगतः तुरीयाख्यः एकविधः एव। साक्षी इदानीं विश्वतैजस प्राज्ञव्यतिरिक्तः साक्षी इति कश्चन वर्तते। सः साक्षी एव तुरीयः इत्युच्यते। तुरीयाख्यः साक्षी तुरीयाख्यः नाम अयं साक्षी अवस्थाभिमानी वा शरीरत्रयाभिमानी वा न भवति, तस्मादेव अयं तुरीयः इत्युच्यते। अवस्थात्रय विलक्षणः, अवस्थात्रय अतीतः, अवस्थात्रयस्यापि द्रष्टा साक्षी, सः एव तुरीयः इत्युच्यते। सर्वानुसन्धाता, अयं सर्वस्य अनुसन्धाता, सर्वस्य प्रकाशयिता भवति। स्वप्नावस्थायाः, जाग्रदवस्थायाः, सुषुप्त्यवस्थायाः अवस्थात्रयस्य अपि अयमेव अनुसन्धाता भवति, अयमेव प्रकाशयिता भवति। तस्मादेव सः साक्षी इत्युच्यते। अवस्थात्रय व्यतिरिक्तत्वात्, अवस्थात्रय अतीतत्वात् अयं तुरीयः इत्युच्यते। विश्वतैजस प्राज्ञापेक्षया तुरीयः चतुर्थः। तत्र माण्डूक्योपनिषदि चतुर्थं मन्यन्ते इत्युक्तमस्ति। माण्डूक्योपनिषदि तुरीयः इति शब्दः नास्ति, उपनिषदि नास्ति, चतुर्थं मन्यन्ते इत्यस्ति। अदृश्यमव्यवहार्यमग्राह्यम् अलक्षणमचिन्त्यमव्यपदेश्यम् एकात्मप्रत्ययसारं प्रपञ्चोपशमं शिवं शान्तम्। चतुर्थं मन्यन्ते स आत्मा स विज्ञेयः इति चतुर्थः इति शब्दः वर्तते। तत्र चतुर्थं मन्यन्ते इति। किन्तु चतुर्थः इत्यस्मिन्नेवार्थे तुरीयः इत्यपि शब्दः संस्कृते वर्तते। तत्र किञ्चित् वार्तिकम् अस्ति। चतुरश्चयतौ आद्यक्षरलोपश्च इति। चतुरः छयतौ छ प्रत्ययः यत् प्रत्ययश्च भवति। चतुर्शब्दात् छ इति प्रत्ययः, यदि छ इति प्रत्ययः भवति तर्हि तुरीयम् इति भवेत्। तुरीय इति।
यदि यत् प्रत्ययो भवति तर्हि तुर्यम् इति भवेत्। तत्र ईकारः न स्यात्, तुर्यम् इति। तुरीयं तुर्यम् इति चतुर्थम् इत्यर्थे एव शब्दद्वयं वर्तते। तस्मात् तदा आद्यक्षरलोपोऽपि भवति। आद्यक्षरलोपः इत्युक्ते च इत्यस्य लोपो भवति, चकारस्य अकारस्य च लोपो भवति। एवं निष्पन्नं तुरीयम् इति पदम्। सिद्धान्तकौमुद्यां दृश्यते चेत् इदं वार्तिकं द्रष्टुं शक्यते, लघुकौमुद्यां नास्ति। तुरीयम् तुरीयाख्यः एकविधः एव। अयं साक्षी एकविधः एव। साक्षी त्रिविधो न भवति। जीवः त्रिविधो भवति, किन्तु साक्षी त्रिविधो न भवति, एकविधः एव भवति। कुतः? तत्र उपाधिभेदेन अपि न क्वचित् भेदः। यद्यपि तिसृषु अवस्थासु उपाधीनां भेदो वर्तते, तथापि साक्षिणः भेदः नास्ति। साक्षी तु एकरूपः एव तिष्ठति। तदुपाधेरेकरूपत्वात्, तदुपाधेः इत्युक्ते साक्षित्वस्य इत्यभिप्रायः। साक्षिणः यत् साक्षित्वं वर्तते तत्तु एकरूपम् एव तिष्ठति। यत्किमपि तस्य पुरतः आगच्छेत्, साक्षी तु सर्वम् एकरूपः एव, एकरूपः सन्नेव प्रकाशयति। एकरूपः सन्नेव जानाति, प्रकाशयति, पश्यति। तस्मात् तत्र साक्षित्वस्य भेदः नास्ति। जाग्रदवस्थायां यत् साक्षित्वं वर्तते तदेव स्वप्नावस्थायामप्यस्ति, तदेव सुषुप्त्यवस्थायामप्यस्ति इति। तत्र साक्षित्वे भेदो नास्ति इत्यतः साक्षिणः एकरूपता एव, तत्र त्रैविध्यं नास्ति। एवं जीवविषये उक्तम्। जीवः ईश्वरः साक्षी इति दृक्पदार्थः त्रिविधः इति पूर्वमुक्तमासीत्। कथम् आरब्धमिदं सर्वम् इति द्रष्टव्यम्। कथम् आरब्धं? दृक् दृश्यं च इति द्विविधः पदार्थः। दृक् दृश्यं च इति। तत्र दृक्पदार्थः त्रिविधः, उपाधिभेदेन त्रिविधो भवति। दृक्पदार्थः उपाधिभेदेन त्रिविधो भवति इत्युक्तमासीत्। कथं त्रिविधः इत्युक्ते ईश्वरः, जीवः, साक्षी च इति त्रिविधः दृक्पदार्थः एतावत्पर्यन्तं विचारितः। इदानीं दृश्यपदार्थः विचार्यते। अविद्या तद्व्याप्य तत्कार्यात्मकः प्रपंचो दृश्यपदार्थः। दृश्यपदार्थः कः? दृश्यपदार्थः एव
प्रपञ्चः इत्यभिधीयते। प्रपञ्चः दृश्यपदार्थः। प्रपञ्चः इत्युक्ते किं किं प्रपञ्चे अन्तर्भवति? तत्र त्रयः पदार्थाः सन्ति। प्रथमः अविद्या इति। अविद्या इति प्रथमः। ततः परं तत्कार्यम् अविद्याकार्याणि, अविद्यायाः यानि यानि कार्याणि सन्ति, वियदादयः, वियदादीनि कार्याणि, वियदादीनि सर्वाण्यपि कार्याणि प्रपञ्चे अन्तर्भवन्ति। अविद्या अविद्या कार्याणि। प्रायः एतद्वयमेवोच्यते, किन्तु अत्र अन्यदपि किञ्चिदुक्तमस्ति। तद्व्याप्यम् अविद्याव्याप्यम् इति। अविद्याव्याप्यम् इत्युक्ते अविद्यासमनियतम् इत्यभिप्रायः। एतत् अविद्याकार्यं न भवति, किन्तु अविद्याव्याप्यं भवति। इत्युक्ते वेदान्ते वयं किं वदामः? अस्माकं षड् अनादयः इति। षडस्माकमनादयः इति सिद्धान्तो वर्तते। जीव ईशो विशुद्धा चित्तथा जीवेशयोर्भिदा अविद्या तच्चितोर्योगः षडस्माकमनादयः इति। तत्र अविद्या चैतन्य संबंधः। अत्र जीव ईशः विशुद्धा चित् एतत्त्रयं दृक्पदार्थे अंतर्भूतम्। जीवेशयोर्भिदा, जीव ईश्वर भेदः इत्यस्ति। जीवेशयोः भेदः। अपरम् अविद्या चैतन्य संबंधः। अविद्या चैतन्य संबंधः एतदपि अनादिः। अविद्या चैतन्य संबंधोऽपि अनादिः इत्युच्यते। नाम अविद्या अनादिः। यदि अविद्या अनादिः तर्हि अविद्या चैतन्यस्य संबंधोऽपि अनादिरेव भवेत्। अपि च जीवेशयोः भेदः अपि अनादिरेव भवति। नाम या ईश्वरः अनादिः, जीवः अनादिः इत्युक्ते जीवेश्वरयोः भेदः अपि अनादिरेव स्यात्। एवं वेदान्ते केचन पदार्थाः अनादयः स्वीकृताः सन्ति। एते अनादयः पदार्थाः अविद्याकार्याणि इति वक्तुं न शक्यते। कार्यं चेत् आदिर्भवेत्, तस्य सादिरेव भवेत्, अनादिः न भवितुमर्हति। तस्मात् एतानि अविद्याकार्याणि न भवन्ति, किन्तु यावत्पर्यन्तम् अविद्या तिष्ठति तावत्पर्यन्तम् एतान्यपि तिष्ठेयुः। अविद्या चैतन्यस्य संबंधः। यावत्पर्यन्तम् अविद्या अस्ति तावत्पर्यन्तम् इदमपि स्यादेव। तस्मात् इदं सर्वम् अविद्या समनियतम्, अविद्या व्याप्यम् इत्युच्यते। अविद्यायाम् अपगतायां सत्याम् एतत् सर्वमपि नश्यति।
यावत्पर्यन्तम् अविद्या तिष्ठति एतानि सर्वाणि तिष्ठन्ति, यदा अविद्या अपगच्छति तदा एतान्यपि अपगच्छन्ति इति कृत्वा एतानि अविद्याव्याप्यानि इत्युच्यन्ते। तस्मात् अत्र दृश्यवर्गे दृश्यकोटौ त्रीणि पदार्थानि युक्तानि सन्ति। अविद्या, अविद्याव्याप्य, अविद्याकार्यात्मकः प्रपञ्चः इति। अविद्या, अविद्याव्याप्याः पदार्थाः, अविद्याचैतन्यसम्बन्धादयः, अपि च अविद्याकार्याणि आकाशादीनि, एतत् सर्वं प्रपञ्चे अन्तर्भूतः, एतत् सर्वं प्रपञ्चे अन्तर्भूतं दृश्यपदार्थः इत्युच्यते। तस्य अपारमार्थिकत्वे अपि व्यावहारिकसत्त्वाभ्युपगमात् न स्वाप्निकपदार्थवत् निरूपणं व्यर्थम्। इदानीं कस्यचन एवं शंका स्यात्, सिद्धान्ते दृश्यपदार्थस्य मिथ्यात्वमुच्यते, अपारमार्थिकत्वमुच्यते, एवं चेत् तस्य निरूपणं किमर्थम् इति। दृश्यपदार्थस्य निरूपणमेव कुतः क्रियते? यदि दृश्यपदार्थः अपारमार्थिकः कल्पितः तर्हि तस्य निरूपणमेव कुतः? तस्य निरूपणेन किं प्रयोजनं वर्तते? यथा स्वप्ने मया ईदृशं किञ्चित् दृष्टम् इति निरूपणं क्रियते चेत् तद्व्यर्थम्। यदि अहं पाठसमये मया ह्यः स्वप्ने किं दृष्टम् इति वदामि, होरां यावत् मया स्वप्ने किं किं दृष्टं रात्रौ इत्येतद् वदामि चेत् कोऽपि न शोष्यति, तद्व्यर्थम्। तथैव यदि प्रपञ्चः दृश्यपदार्थः अपारमार्थिकः तर्हि तस्य निरूपणेन किं प्रयोजनम् इति केनचित् चोद्यं स्यात्। तदा आचार्यो वदति, यद्यपि दृश्यपदार्थः अपारमार्थिकः तथापि ये दृश्यपदार्थाः अत्र निर्दिष्टाः ते न स्वप्नपदार्थवत् प्रातिभासिकाः, ते प्रातिभासिकपदार्थविलक्षणाः। तस्मात् तेषां व्यावहारिकी सत्ता वेदान्ते अभ्युपगम्यते। तस्य अपारमार्थिकत्वे अपि व्यावहारिकसत्त्वाभ्युपगमात् एतेषां पदार्थानाम् अविद्यादीनां व्यावहारिकसत्त्वम् अभ्युपगम्यते। व्यावहारिकी सत्ता अभ्युपगम्यते। अत्र एतदवगन्तव्यं, व्यावहारिकसत्त्वं नाम पारमार्थिकसत्त्वापेक्षया अन्यत् किमपि सत्त्वं वर्तते इति नार्थः। व्यवहारसमये नाम अविद्यादशायाम् इदं सर्वं सत्यवद् भासते
इत्येव तस्य अभिप्रायः। व्यवहारदशायां यावद्विद्योदयं सत्यत्वेन भासते तस्मात् इयं व्यावहारिकी सत्ता इत्युच्यते। तत्र कश्चन पूर्वपक्षः अन्यत्र क्वचित् मया दृष्टम्, अन्यत्र अन्यस्मिन् कस्मिंश्चित् ग्रन्थे मया कश्चन पूर्वपक्षः भाट्टोक्तः पूर्वपक्षः आसीत्। भाट्टाः एवं ब्रुवन्ति, यदि अस्य प्रपञ्चस्य व्यावहारिकी सत्ता स्वीक्रियते तर्हि ब्रह्मणः अन्या सत्ता वर्तते इत्यायाति। ब्रह्मणः अन्या अपि काचित् सत्ता वर्तते इत्युक्तं भवति। एवं चेत् तत्र द्वैतापत्तिरस्ति। ब्रह्मणः सत्ता अन्या, प्रपञ्चस्य सत्ता अन्या इति सत्ताद्वयं स्यात् इति तत्र द्वैतापत्तिरस्ति इति कस्यचित् आक्षेपः। तत्र वयं वदामः व्यावहारिकी सत्ता इत्युक्ते तत्र अन्या काचित् सत्ता इति न अस्माकम् अभिप्रायः, किन्तु यावज्ज्ञानोदयं यावद्विद्योदयं सत्यत्वेन भासते इत्येव तस्य अभिप्रायः। न स्वाप्निक पदार्थवत् निरूपणं व्यर्थम्, तस्मात् स्वाप्निक पदार्थवत् स्वप्नदृष्ट गजादि पदार्थवत् अस्य निरूपणं व्यर्थं न भवति। नाम प्रक्रियायाम् अस्य उपयोगः अस्ति इत्यभिप्रायः। यद्यपि ज्ञानोदयाद् ऊर्ध्वम् अस्य प्रयोजनं किमपि नास्ति, तथापि प्रक्रियायाम् उपदेशे अस्यापि प्रयोजनम् अस्ति इति कृत्वा तत्र उपदेशः न व्यर्थः। उपासनादौ उपयोगादिति कुत्र अस्य व्यावहारिकद्वैतस्य व्यावहारिक दृश्यपदार्थानाम् उपयोगः कुत्र इति आचार्य स्वयमेव ब्रूते। उपासनादौ उपयोगात्, उपासनायाम् अस्य उपयोगः अस्ति। दृश्यपदार्थस्य उपयोगः उपासनायाम् अस्ति। यथा आदित्यो ब्रह्मेत्युपासीत, आदित्ये ब्रह्मदृष्टिः कृत्वा, आदित्ये ब्रह्मदृष्टिं कृत्वा तस्य उपासनं क्रियते। एवं उपनिषत्सु अपि बहूनि उपासनानि उपदिष्टानि सन्ति चित्तैकाग्र्यसिद्ध्यर्थं। तत्र एतेषाम् उपयोगः अस्ति। उपासनासु प्रायः दृश्यानि एव प्रतीकत्वेन स्वीक्रियन्ते। उपासनादौ तस्य आदिपदं वर्तते। उपासनादौ इत्युक्ते आदिपदात् प्रक्रियायाम् अपि तस्य उपयोगः अस्ति इति वक्तुं शक्यते।
उपासनादौ उपयोगात् इति। तस्मात् तत्र दृश्यपदार्थस्य अपारमार्थिकत्वे अपि वेदान्ते तस्य निरूपणं न व्यर्थम् इति कस्यचित् शङ्कायाः समाधानमभिहितम्। सोऽपि त्रिविधः, सोऽपि नाम दृश्यपदार्थोऽपि त्रिविधः। पूर्वं त्रैविध्यम् एकरूपेण उक्तम्, तत् अविद्या तद्व्याप्य तत्कार्यात्मकः इति त्रैविध्यं तथा उक्तम्। इदानीम् अन्येन प्रकारेण त्रैविध्यम् उच्यते। अव्याकृतमूर्त अमूर्तभेदात् इति त्रैविध्यम् उच्यते। प्रायः क्लेशो वर्तते, संपर्के क्लेशः अस्ति, तस्मादिदानीं स्थापयामः, क्षम्यताम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।